श्री परमात्मने नमः। विष्णु सहस्रनाम स्तोत्रम यस्य स्मरणमात्रेण जन्म संसार बंधनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। नमस्त समस्त भूतानां देवताय भूभृते अनेक रूप रूपाय विष्णवे प्रभविष्णवे। वैशंपायनुवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत। युधिष्ठिरुवाच किमेकं देवतं लोके किं वाप्येकं परायणं स्तुवन्तः कमर्चन्तः प्राप्नुयुर्मानवः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपनमुच्यते जन्तुर्जन्म संसार बन्धनात्। भीष्मोवाच जगत्प्रभं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषं व्ययं ध्यायन् स्तुवन्नमस्यंश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिको भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवेरर्चे नरः सदा। परमं यो महत्तेज परमं यो महत्तप परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मंगलानां च मंगलम् देवतं देवतानां च भूतानां यो व्ययः पिता। यत् सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव विवक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणुपावभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मना ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभो भूतकृत भूतभृद भावो भूतात्मा भूतभावना भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदां नेता प्रधानपुरुषेश्वरः नरसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शिवः स्थाणुर्भूताधिर्निधिर्व्ययः सम्भवो भावनो भर्ता प्रभवः परपुरेश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मर्प्रभो विश्वकर्मा मनुस्तुष्टा स्तविष्टस्तविरो ध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्ष प्रतर्दनः प्रभूतश्रीकगुप्धामः पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठ श्रेष्ठ प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धनवी मेधावी विक्रमः क्रम अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान्। सुरेशः शरणं शर्म विश्वरेतः प्रजाभव अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धि सर्वादिरुच्यतः वृषा कपिर्मेयात्मा सर्वयोगविनिश्रितः वसुर्वसुमनः सत्यः समात्मा समित्तः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरः बभ्रुर्विश्वयोनिसुतिस्रवः अमृतः शाश्वतः स्थाणुर्वरारोहो महातपः सर्वगः सर्वविद्भानुर्विश्वक्षयनो जनार्दनः वेदो वेदविदव्यङ्गो वेदांगो वेदवितकविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मः चतुर्व्योश्च चतुर्दष्टः चतुर्भुजः भ्रातृष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनगो विजयो जेता
विश्वयोनिः पुनर्वसु उपेन्द्रो वामनः प्रांशुर्मोघः शुचिरुर्जितः अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो यमः वैद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादितिः अनिर्देश्य वपुः श्रीमान् मेयात्मा महाद्वितिकः महेश्वासो महीव्रता श्रीनिवासः शतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदां पतिः मरीचिर्दम्नो हंसः सुपर्णो भुजगौत्तमः हिरण्यनाभः सुतप्पः पद्मनाभः प्रजापतिः अमृत्यु सर्वदिक् सिंहः संधाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरार्यः गुरुर्गुरुत्तमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषः सृग्वी वाचस्पतिरुदार्धी अग्रणीर्ग्रामणिः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात आवर्तनो निवृत्तात्मा संवृतः संप्रवर्तनः अह संवर्तको वहनिर्निलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वधृग विश्वभुग विभो सत्कृतः सत्कृतः साधुर्जहनुर्नारायणो नरः असंख्यो प्रमेयात्मः विशिष्टः शिष्टकृच्छुचि सिद्धार्थ सिद्ध संकल्पः सिद्धिदः सिद्धिर्साधन वृखा हि वृषभो विष्णुर्वृषपर्वः वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नेकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजोदितिद्धरः प्रकाशात्मा प्रतापनः ऋद्धः स्पष्टाक्षरो मंत्रचंद्रांशुर्भास्करज्योतिः अमृतांशुद्धवो भानु शशबिन्दु सुरेश्वरः औषधं जगतः सेतु सत्यधर्म पराक्रमः भूतभव्य भवनाथः पवनः पावनो नलः कामः कामकृतः कान्तः कामः कामप्रदः प्रभु युगादिकृद्ध युगावृतो नेकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजितः इष्टो विशिष्टशिष्टेष्ट शिखण्डी नहुसवपुः क्रोधः क्रोधकृतकृतः विश्वबाहुर्महिद्धरः अच्युतः प्रतितः प्राणदो वासवानुजः अपां निधिरधिष्ठान प्रमतः प्रतिष्ठितः स्कंधः स्कंधधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेव पुरन्दरः अशोकस्तारणास्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावृतः पत्नी पद्मनिपेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरवृतः महऋद्धिरिद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः सर्वो भीमः संयुक्तो हविर्हरि सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमितासनः उद्भवः शोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धी परम स्पष्टुष्टः पुष्ट सुभक्षणः रामो विरामो विरजो मार्गो नयो नयो नयः वीरा शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथु हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः काल परमेष्टि परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः स्थावरस्थाणु प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधन अनिर्विणः स्तविष्टो भूधर्मयुपो महामख नक्षत्रनेमि नक्षत्री शमः साम समीहन यज्ञो महिज्यश्च यतो सत्रं सतां गतिः सर्वदर्शी मुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुवृतः सुमुखः सूक्ष्मः
सुघोष सुखदः सुहृतः मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववसो व्यापी नेकात्मा नेककर्म कृतः वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुव धर्मकृतः धर्मी सद शतक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गवस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वर आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृदभोक्ता कपीन्द्रो भूर्दक्षिणः सोमपोमृत सोमः पुरुजितः पुरुषोत्तमः विनियोजय सत्यसन्धो दासारः सात्वतां पतिः जीवो विनियतां साक्षी मुकुन्दो मित्रविक्रमः आम्भो निधिरनन्तात्मा महोदधीशयो अन्तकः अजो महार्ह स्वाभाव्यो यदा मित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः तदज्ञो मेदिनीपतिः त्रिपद श्रीदशाध्यक्षो महाशृङ्गकृतान्कृतः महावरहो गोविन्दः कुशीर्णः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तचक्रगदाधरः वेदः स्वाङ्गोजितः कृष्णो दृढशङ्कर्ष्णोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामना भगवान भगानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिशत्तमः सुधन्वा कण्ठपरशुर् दारुणो द्रविणप्रदः दिविस्पृकः सर्वदृगः व्यासो वाचस्पतिर्योनिजः त्रिसामासामगः साम निर्वाणं भेषजं विशक सन्न्यासकृशं शान्तौ निष्ठा शान्तिः परायणं स्वभाङ्गः शान्तितः सृष्टा कुमुदः कुवलेशय गौहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवृत्ति निवृत्तात्मा संक्षिप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपतिः श्रीमताम्बरः श्रीशः श्रीधः श्रीशः श्रीनिवास श्रीनिधि श्रीभावनः श्रीधर श्रीकरः श्रेय श्रीमान् लोकत्रयाक्षयः स्वक्षः स्वङ्गः सदानन्दो नन्दिर्ज्योति गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः उदीर्णः सर्वतश्च चक्षुर्निशः शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः आर्तिस्मानार्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरक्तः प्रद्युम्नो मित्रविक्रमः कालनेमिनिहावीर शौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिया हरि कामदेवः कामपालः कामीकान्तः कृतागमः अनिर्दिश्य पुरविष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृतः ब्रह्मा ब्रह्म विवर्धनः ब्रह्मविद ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रिया महाक्रमो महाक्रमा महातेजा महोरगः महाकृतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तवः प्रिया स्तोत्रं स्तुतिः स्तोतारण प्रियः पूर्णः पूर्यतः पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिः सत्कृतिः स्था सद्भूति सत्परायणम् शूरसेनो यदुश्रेष्ठः सन्निवास सुयामुनः भूता वासो वासुदेवः सर्वासुनिलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिर्व्यक्तः शतमूर्तिशतासनः एकोनेकः सवाहकः किं यत्तत् पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णो वर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो गताशीरश्चलाश्चल अमानिमानदो मान्यो लोकस्वामी त्रिलोकत्रिकः सुमेधा मेधजो धन्यः सत्यमेधा धराधरा तेजो वृखो दिदुत्तरः
सर्वशस्त्रवृताम्बरः प्रग्रहो निग्रहो व्यग्रो नेकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहो चतुर्गश्च चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेदविदेकपात समावर्तो निवृत्तात्मा दुर्जयो दुर्तिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगः स्वतंतुस्तंतुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मः कृतागमः उद्भवः सुंदरः सुंदो रत्ननाभः सुलोचनः अर्को वाजसनः श्रृंगी जयन्तः सर्वविद्यैः स्वर्णबिन्दुरक्षोभ्य सर्वभागीश्वरेश्वरः महारथो महाकृतौ महाभूतो महानिधि कमलः कुन्दरः कुन्द प्रजन्य पावनो नीलः अमृतांशमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः हरितसिद्धः शत्रुजित्तशत्रुतापनः निग्रोधोदम्रो सत्तः चाणुरान्ध्रनिषूदनः सहस्राशि सप्तजिह्वः सप्तेधा सप्तवाहनः अमूर्तिर्नगोचिन्त्यो भयकृत भयनाशनः अणुर्वृत्कृशः स्थूलो गुणर्भृन्निर्गुणो महान् अधत स्वततः स्वास्यः प्रागवंशो वंशवर्धनः भारभृत कथितो योगी योगी सः सर्वकामदः आश्रमः श्रवणः साम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्वान सात्विकः सत्य सत्य धर्म परायणः अभिप्रायः प्रियोरः प्रियकृतः प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्भुतभगविभो रविर्विरोचनः सूर्य सवितारविलोचनः अनन्तो हुतभुगभोक्ता सुखदोनेकजोऽग्रजः अनिर्विणः सदा मनसि लोकाधिष्ठानमुद्भुतः सनातः सनातनतमः कपिलः कपिरप्ययः स्वस्तिकृतः स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रः कुण्डलीचक्री विक्रमूर्जित शासनः शब्दात्मकः शब्दसः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः समिणाम्बरः विद्वतमो वितमय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृत्यः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्रीर् अर्जितं मन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशा अनादिर्भूर्भुव लक्ष्मी सुवीरो रुचिराङ्गदः जननो जन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहास प्रजाग्रह ऊर्ध्वगः सत्पथाचार प्राणदः प्रणवः प्रमाणं प्राणनिलयः प्राणवृत प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्मृत्युजराधिकः भूर्भुवस्सरुस्तारः शवितः प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहना यज्ञभृद यज्ञकृत यज्ञभुग यज्ञसाधनः यज्ञान्तकृत यज्ञगुह्यं मनमन्नाद एव च आत्मयोनि स्वयं जातो बेखानः सामगायनः देवकी नन्दनः सृष्टा क्षितिशः पापनाशनः शङ्खभृन्नन्दकी चक्री साङ्गधन्वा गदाधर रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणार्युधः ॐ नमः ते इतीदं कीर्तनीयस्य केशवस्य महात्मना नाम्नां सहस्रं दिव्य नामशेषेण प्रकीर्तितं यदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुन्नेह च मानवः वेदान्तको ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्वाच्छुद्रः सुखं वाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी च अर्थमाप्नुयात् कामान् वाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान् यः सदोत्थाय श्रुतिस्तदमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञातिप्रधान्यमेव च अचला श्रियं वाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदप्नोति वीर्यं ते स विन्दति
भवत्यरोगो धृतिमानः बलरूपगुणान्वितः रोगार्तो मुच्यतो रोगात् बद्धो मुच्येत बन्धनात् भयानमुच्येत भीतस्तु मुच्येताप्नः आपदः दुर्गाण्यतितरत्यासु पुरुषः पुरुषोत्तमः स्तवन्नाम सहस्रेण नित्यं भक्ति समन्वितः वासुदेवाश्रयो मृत्युः वासुदेवपरायणः सर्वपाप विशुद्धात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानां स्वं विद्यते क्वचितः जन्ममृत्युर्जरा व्याधिं भयं नैवोपजायते यं स्तुं धियानः सदा भक्ति समन्वितः युज्येतात्मसुखशान्ति श्रीधरती स्मृति कीर्तिभिः न क्रोधो च न मात्सर्यं न लोभो न स्वामति भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौ सचन्द्रार्कनक्षत्रार्थं दिशो भूर्महोदधि वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं सयसोरगराक्षसं जगदवशे वर्तते तं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्माकान्यः क्षेत्रं क्षेत्रज्ञ एव च सर्वगमानापाचार प्रथमं परिकल्पते आचार प्रभवो धर्मो धर्मस्य प्रभुर्च्युतः ऋषिः पितरो देवा महाभूतानि धातवः जङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा सांख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानम् एतत् सर्वजनार्दनात् एको विष्णुर्महद्भूतं पृथक् भूतान्येक्षः त्रिलोकान् व्याप्य भूतात्मा भुक्ते विष्णु भुगव्ययः एवं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेद्य इच्छेत पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरं मजं देवं जगतः प्रभरवाप्ययं भजन्ति ये पुष्कराक्षं न तयान्ति पराभवम् ॐ विष्णवे नमः। ॐ तत्सत् श्रीमहाभारते शतसहस्रायां संहितायां वैयासिक्यामानुशासनिके पर्वणि भीष्मयुधिष्ठिरसंवादे श्रीविष्णोर्दिव्यसहस्रनाम स्तोत्रम् ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं योगिविरजां वन्दे विष्णुं सर्वलोकैकनाथम्। ॐ विष्णवे नमः प्रविष्णुं महाविष्णवे नमः।